येनाक्षरक्षमाम्नाय अधिगम्यं महेश्वरात् कृतं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्यं तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्त कौमुदीयं विरच्यते। वयं कियत्पर्यन्तं दृष्टवन्तः? सपोजनि 1472 अभवत्। किं सूत्रम्? 1472 आयुध अभवत्। षण्डिगादिभ्यो ण्यः इति षण्डिकादिभ्यो ञः। सूत्रपर्यन्तम्। आम्। अस्तु, अग्रिमं सूत्रमस्ति सिन्धुतक्षशिलादिभ्यो नञौ इति सूत्रम्। सिन्धुतक्षशिलादिभ्यो अणञौ इति सूत्रम्। गणः अस्ति, सिन्ध्वादिगणः अस्ति, अनन्तरं तक्षशिलादिगणः अस्ति। गणद्वयं सिन्धु तक्षशिलादिभ्यो इति गणः। तत्र सिन्ध्वादिगणः इति एकः गणः, अनन्तरं तक्षशिलादिगणः इति अपरः गणः। तत्र सिन्धु, वर्णु, मधुमत्, कम्बोज, साल्व, कश्मीर, गन्धार, किष्किन्धा, उरसा, दरद, गन्धिका इति एते शब्दाः सिन्ध्वादिगणे भवति। तक्षशिलादिगणे तक्षशिला, वत्सोद्धरण, कैर्मेदुर, ग्रामणी, छगल, क्रोष्टुकर्ण, सिंहकर्ण, संकुचित, किन्नर, कांडधार, पर्वत, अवसान, बर्बर, कंस इति एते शब्दाः भवन्ति तक्षशिलादिगणे। तर्हि एवं सिन्धुआदिगणः तक्षशिलादिगणः इति गणद्वयं। तत्र अभिजनः येषां भवति, यस्य अभिजनः भवति, सिन्धुः अभिजनः, पूर्वनिवासः, पूर्विकानां निवासस्थानम्। अभिजनः इति वयं ह्यः पठितवन्तः। अभिजन यत्र स्वयं वसति सः निवासः, यत्र पूर्वैः उषितं सः अभिजनः इति भेदः। इदानीं यत्र निवसति स निवासः इत्युच्यते, यत्र पूर्विकैः उषितं सः अभिजनः इति व्यवह्रियते इति। तर्हि सिन्ध्वादिप्रदेशः यस्य अभिजनः ततः अण् भवति तस्मिन् अर्थे। तक्षशिलादि यस्य अभिजनः भवति तस्माद् अञ् प्रत्ययः भवति। एवम् अणञौ इति तत्र सिन्ध्वादिगणपठितशब्देभ्यः अभिजन इत्यर्थे अण् प्रत्ययः, तदेव सिन्ध्वादिभ्यः अण्, तक्षशिलादिभ्यः अन्य स्यात् इति उक्ते अर्थे। उक्ते अर्थे इत्युक्ते पूर्वोक्ते अर्थे। पूर्वोक्तार्थः कः? अभिजनः इत्यर्थः। अभिजनः इत्यर्थे तत्र किं भवति? पूर्वोक्ते अर्थे अभिजनः इत्यर्थे इति आशयः। तत्र किमस्ति? तत्र अनुवृत्तिः अस्ति खलु, सः अभिजनः इति तु अनुवृत्तिः भवति। अभिजनः इति अनुवर्तते, सो अस्य इति अनुवर्तते। शेषे तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एते सर्वे तत्र अधिकाराः अपि भवन्ति। तर्हि एते सर्वे अधिकाराः तत्र भवति। तर्हि उदाहरणं पश्यामः वयम्। उदाहरणं पश्यामः। यदा सिन्धु इति प्रदेशः, सिन्धु इति कश्चन प्रदेशः, सिन्धु
अभिजनः अस्य अर्थात् यस्य पूर्विकानां निवासः सिन्धुदेशः तर्हि यदि एवं सः कीदृशः भवति तस्य नाम भवति सैन्धवः कश्चन सैन्धवः इत्युक्ते सिन्धुः अभिजनः यस्य सः इति सैन्धवः अभिजनः पूर्विकानां निवासस्थानम् इत्यर्थः अभिजनः पूर्विकानां निवासः तर्हि सिन्धुः अभिजनः यस्य इति विग्रहे सिन्धु शब्दात् सिन्धु तक्षशिलादिभ्यो अणञौ इति सूत्रेण अण् प्रत्ययः भवति अण् प्रत्ययः भवति अण् प्रत्ययः भवति अण् प्रत्ययः भवति चेत् सिन्धु आदिवृद्धि भवति णित् अस्ति इति कृत्वा आदिवृद्धि भवति सैन्धु आ यदा उकारान्तशब्दः अस्ति इति कृत्वा ओर्गुणः इति सूत्रेण गुणः भवति ओर्गुणः इति सूत्रेण गुणः भवति तर्हि सैन्धो आ एचोयवायावः इति सूत्रेण तत्र अवादेशः सैन्धव इति प्रातिपदिकं तस्मात् सुप्रत्यये ऋत्वे विसर्गे सैन्धवः इति रूपं भवति सिन्धुः देशविशेषः इति पश्यतु अत्र मनोरमायाम् उक्तं सिन्धुः देशविशेषः अभिजनः अस्य इति सिन्धुर्नाम देशविशेषः सः देशः अभिजनः अस्य इत्यर्थे सैन्धवः तक्षशिला नगरी अभिजनः अस्य इति ताक्षशिलः इति रूपं यदि यस्य कस्यापि अभिजनः तक्षशिला नगरी अस्ति तर्हि सः ताक्षशिलः इत्युच्यते तस्य नाम किं भवति ताक्षशिलः अर्थात् यस्य कस्यापि पूर्विकः तक्षशिलायां निवसति पूर्विकाः आसन् इति तत्र ताक्षशिलः इति रूपं भवति ताक्षशिलः तक्षशिला अन्यप्रत्ययः भवति तत्र सिन्धु तक्षशिलादिभ्यो अणञौ इति अस्ति खलु तर्हि तत्र किं भवति अन्यप्रत्ययः भवति पूर्वं सिन्ध्वादिगणतः अण् प्रत्ययः तक्षशिलादिगणतः किं भवति अन्यप्रत्ययः भवति अन्यप्रत्यये सति तत्र कथं रूपं भवति तक्षशिला एवं पूर्वोक्तप्रकारेण तक्षशिला आदिवृद्धि ताक्षशिला यस्यति च इति सूत्रेण तत्र आकारस्य लोपः भवति तर्हि ताक्षशिला सुप्रत्यये ऋत्वे विसर्गे ताक्षशिलः इति रूपं भवति अग्रिमसूत्रं किञ्चित् पठितुं किञ्चित् विचित्रं सूत्रमस्ति तुदी सलातुर वर्मती कूचवारा ढक्षण्ढन्यकः इति सूत्रं पठितुं किञ्चित् प्रयासः करणीयः भवति तुदी शालातुर तदेव तुदी शलातुर शब्दः भवति तुदी शलातुर अत्र यद्भवतां स्क्रीन् मध्ये यद् दृश्यते तत्र सलातुर इति दृश्यते वस्तुतः शलातुर इति शकारः अस्ति तत्र तुदी शलातुर वर्मती कूचवार एते शब्दाः किमस्ति प्रदेशनाम एतानि सर्वाणि अपि प्रदेशनामानि सन्ति देशवाचकशब्दाः तुदी शलातुर वर्मती कूचवारात् इति तत्र पदम् एवं भवति पदं तु द्विपदं सूत्रमस्ति एकं पदम् एतत् किं तुदी शलातुर वर्मती कूचवारात् इति एकं पदं ठक्छण्ठन्यकः इति अपरं पदं ठक्छण्ठन्यकः के प्रत्ययः ठक् प्रत्ययः छन् प्रत्ययः ढञ् प्रत्ययः यक् प्रत्ययः यद् चत्वारः प्रत्ययाः चत्वारः शब्दाः चत्वारः प्रत्ययाः तर्हि तत्र अत्र गणः नास्ति प्रातिपदिकानां प्रातिपदिकानि भवन्ति तुदी
इति एकं प्रातिपदिकं, शलातुर इति अपरं प्रातिपदिकं, वर्मति इति एकं प्रातिपदिकं, कूचवार इति एकं प्रातिपदिकम्। अत्र शेषे अनन्तरं तद्धिताः ज्ञाप्रातिपदिकात् इत्यादि सर्वम् अनुवर्तते। अभिजनः इत्यनुवर्तते। अभिजनार्थे अस्ति अयं नियमः। अभिजनार्थे तुति पश्यतु, तत्र मनोरमायामस्ति तुति शलातुर वर्मति कूचवार एभ्यः प्रथमान्तेभ्यः यदा तुति इति शब्दात् अभिजन इत्यर्थे ठक् प्रत्ययः, शलातुर इति शब्दात् अभिजन इत्यर्थे छण् प्रत्ययः, वर्मति इति शब्दात् अभिजन इत्यर्थे ठञ् प्रत्ययः, अनन्तरं कूचवार शब्दात् यक् प्रत्ययः। तद् एते स्युः अस्य अभिजन इत्यर्थे इति सूत्रार्थः कौमुद्यां मनोरमायां दत्तमस्ति, भवन्तः तद् नोट् कुर्वन्तु। किम् अस्ति? तुति यथासङ्ख्यमनुदेशः समानाम् इति परिभाषासूत्रम् अत्र प्रवर्तते। यथासङ्ख्यमनुदेशः समानाम् इति परिभाषा। तत्र तुति शलातुर वर्मति कूचवार एभ्यः प्रथमान्तेभ्यः ठक् छण् ठञ् यक् एते स्युः अस्य अभिजन इत्यर्थे इति उक्तम्। अस्य अभिजन इत्यर्थे इति अभिजनार्थे एव भवति। तर्हि एकवारं वयम् एकैकम् उदाहरणं पश्यामः। तुति अभिजनः अस्य इति तौदेयः। तुति इति शब्दः, तुति इति प्रदेशः कुत्र अस्ति इति वस्तुतः तस्य सः देशः इदानीं कुत्र अस्ति इति वयं न जानीमः। पुरातननाम अस्ति, तेन कारणेन इदानीं कस्यपि तस्मिन् विषये अधिकज्ञानं नास्ति। तेन कारणेन तद् तुति इति शब्दः, तुति इति कश्चन प्रदेशः, तुति अभिजनः अस्य, अर्थात् तुति इति प्रदेशः कस्यचित् पूर्विकानां निवासः, तर्हि सः तौदेयः इत्युच्यते। तस्य नाम किं भवति? सः तस्य परिचयः तौदेयः इति भवति। अर्थात् तौदेयः नाम तुति अभिजनः अस्य इति तौदेयः। तत्र कः प्रत्ययः भवति? तुति इति शब्दात् प्रथमं प्रत्ययः अस्ति ठक् प्रत्ययः भवति। ठक् प्रत्ययस्य इत्यस्य आयनेयीनीयसूत्रेण एय आदेशः भवति। ठ इत्यस्य एय आदेशः। तर्हि तुति एय। ठक् इति कित् अस्ति, ककारः इत् अस्ति, तत्र कित् अस्ति इति कृत्वा किति च इति सूत्रेण आदिवृद्धि। तर्हि तु इति आदिवृद्धिः भवति चेत् तौदि इति भवति। तौ भवति तौदी एय। यस्य इति च इति सूत्रेण ईकारलोपः, तौदी इत्यस्य ईकारस्य लोपः भवति तौद एय तौदेय। तौदेय सुप्रत्ययरुत्ते विसर्गे तौदेयः इति रूपं भवति। तौदेयः इति रूपं भवति। अग्रिमम् उदाहरणमस्ति शालातुरीयः। शालातुरीयः पाणिनिः। शालातुरीयः इति पाणिनेः पर्यायवाची शब्दः महाभाष्ये उक्तः अस्ति। शालातुरीयः इत्युच्यते। शलातुरग्रामः पाणिनेः जन्मस्थानमस्ति। इदानीं वयम् इदानीन्तन पाकिस्ताने लाहोर् इत्युच्यते सः प्रदेशः। शालातुर इत्युक्ते इदानीन्तन लाहोर्। पाणिनेः जन्म तत्र अभवत्, तेन कारणेन पाकिस्तान् मध्ये तत्र स्टाम्प् अस्ति पाणिनेः नाम्ना चित्रेण सह। पोस्टल् स्टाम्प् पाकिस्तान् गवर्नमेंट तद् प्रकाशितमस्ति। पाणिनेः पोस्टल् स्टाम्प् अस्ति, कारणं पाणिनेः जन्मस्थानं पाकिस्तानम् अस्ति, इत्युक्ते पुरातनभारतं, पाकिस्तानं।
तद् शलातुर इति ग्रामः। शलातुरग्रामः इत्युक्ते इदानीन्तन लाहोर्। तर्हि यस्य निवासः अभिजनः शलातुरः अभिजनः अस्य शलातुरः अभिजनः अस्य इति विग्रहे शलातुर शब्दात् अनेन सूत्रेण छन् प्रत्ययः भवति। द्वितीयः प्रत्ययः एकैकस्मात् एकैकः प्रत्ययः। द्वितीयः प्रत्ययः अस्ति छन्। छन् प्रत्ययः भवति णित् अस्ति। अनन्तरं छ इत्यस्य स्थाने ईय आदेशः भवति। ईय आयनेयनीय। तर्हि शलातुर ईय शलातुर ईय णित् अस्ति। तद्धिदेष्वचामादेः इति आदिवृद्धि। तर्हि शालातुर ईय शालातुर ईय यस्य च इति अकारलोभे शालातुरीय इति शब्दः भवति। शालातुरीयस्तु पाणिनिः इत्यर्थः। अग्रिमं वार्मतेयः इति शब्दः। वार्मतेयः वार्मतेयः इति वर्मति इति अस्ति प्रदेशः। वर्मति इति कश्चन प्रदेशः। वाह्नीक अनन्तरं कपिश एतयोः द्वयोः मध्ये यः प्रदेशः भवति सः वर्मति इति प्रदेशः। वर्मती अभिजनः यस्य इति विग्रहवाक्यं। वर्मती अभिजनः यस्य इति विग्रहवाक्यं। तत्र वर्मती शब्दात् अनेन सूत्रेण पूर्वोक्तसूत्रेण कः प्रत्ययः भवति? ठञ् प्रत्ययः भवति। ठञ् प्रत्ययः भवति पूर्वोक्तप्रकारेण एय इति आदेशः भवति। एय आदेशः भवति चेत् वर्मती एय आदिवृद्धि वार्मती एय यस्येति च इति इकारलोपः वार्मत एय वार्मतेय इति भवति। विशेषतया किमपि वक्तव्यं नास्ति। अग्रिममस्ति किम् उदाहरणमस्ति? कूचवारशब्दः। पुरातन कूच् इति प्रदेशः। कूच् तत्र काम्बोजस्य समीपे भवति। काम्बोजस्य समीपे भवति काम्बोज। कूच् इति उच्यते। कूचवार इति संस्कृते कूचवारः अभिजनः अस्य। कूचवारः अभिजनः अस्य इति इत्यर्थे कूचवारः अभिजनः अस्य। कूचवारः अभिजनः अस्य इति विग्रहे किं भवति? कूचवार शब्दात् यक् प्रत्ययः। यक् आदिवृद्धि भवति। कित् अस्ति। यक् कित् अस्ति। ककारः इत् अस्ति। तेन कारणेन किति च इति आदिवृद्धि। तर्हि कौ भवति। कौचवार य यस्य इति च इति अकारलोपः। तर्हि कौचवार्य कौचवार्य इति रूपं भवति। कौचवार्य इति प्रातिपदिकं। तत्र प्रथमा एकवचने सुप्रत्ययुक्ते विसर्गे कौचवार्यः इति रूपं भवति। कौचवार्यः। अभिजन विषयः अत्र समाप्तः। निवास विषयः अत्र समाप्तः। भक्तिः इति अग्रिमं सूत्रं। भक्तिः भज्यते सेव्यते इति भक्तिः। अर्थात् यस्य कस्यापि भजनं करोति, यस्य कस्यापि सेवां करोति तद् वस्तुतः भक्ति इत्युच्यते। भज्यते सेव्यते इति। सो अस्य इति अनुवर्तते। अत्र सो अस्य इति अनुवर्तते। शेषे तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एते सर्वे अधिकाराः अत्र सो अस्य इति अनुवर्तते। तर्हि तस्य आधारेण किं भवति? एतस्य अर्थः प्रथमा समर्थ भक्ति समानाधिकरण प्रातिपदिकेभ्यः यथा विहितं प्रत्ययाः स्युः इति
सूत्रार्थः तत्र किं भवति सो अस्य भक्तिः सः अस्य भक्तिः इत्यर्थे प्रथमान्तात् भिन्न प्रत्ययाः स्युः इत्यर्थः किमस्ति सः अस्य भक्तिः अर्थात् एतस्य अत्र भक्तिः अस्ति कस्मिंश्चित् भक्तिः अस्ति अथवा तस्य भक्तिस्थानम् एषः इति भिन्न जनानां कस्यचित् राज्ञी भक्तिः भवति कस्यचित् भगवती भक्तिः भवति भिन्न विषयेषु भक्तिः भवति कस्यचित् शास्त्रे भक्तिः भवति एवं तदनुसारं तर्हि नारायणस्य भक्तः भवति शिवस्य भक्तः भवति शङ्करे भक्तिः भवति यस्य कस्यापि एवमेवं तद् तस्मिन् अर्थे सो अस्य भक्तिः इत्यर्थे प्रथमान्तात् प्रत्ययः स्युः इत्यर्थः तत्र उदाहरणं तत्र पश्यतु प्रथमम् उदाहरणं सृघ्नः इति अस्ति भक्तिः इति केवलम् एतदेव इति नास्ति भक्तिः इति रुचिः अपि भवितुमर्हति अभिरुचि अपि भक्तिः भवति केवलं भक्तिः इति भगवत्पुरतः गत्वा यद् करोति तदेव भक्तिः इति नास्ति अत्र भक्तिशब्दस्य अभिरुचि इत्यपि अर्थः अस्ति तदग्रे वदामि भक्तिः इति केवलं अभिरुचि रुचि इति सर्वेषु अर्थेषु अत्र भक्तिशब्दः प्रयुक्तः सृघ्णः भक्तिः अस्य इति सृघ्णः सृघ्णः यदा उदाहरणं सृघ्णदेशः यस्य कृते बहु भक्तिस्थानमस्ति अर्थात् तस्य सृघ्णः भक्तिः अस्य सृघ्णः भक्तिः अस्य अर्थात् यः सृघ्णदेशस्य सेवां करोति इत्यर्थे यः सृघ्णदेशम् इच्छति सृघ्णदेशस्य सेवां करोति तत्र रुचिः अस्ति इति सः सृघ्णः अण् प्रत्ययः भवति सृघ्णः इति रूपं बहुवारम् आगतम् अहं विवरणं न करिष्यामि अग्रे अचित्ताद् आदेशकालाद् ठक् इति अग्रिमं सूत्रम् अचित्ताद् आदेशकालात् ठक् इति त्रिपदं सूत्रम् अचित्ताद् आदेशकालात् अचित्ताद् आदेशकालात् ठक् इति त्रिपदं सूत्रम् तत्र एवमस्ति पश्यतु भवन्तः अत्र देशकालव्यतिरिक्त अप्राणिवाचिनः ठक् स्यात् उक्तविषये इति अस्ति किमस्ति एकवारं पश्यतु देशकालव्यतिरिक्त अदेशकाल इति अस्ति सूत्रे अस्ति अदेशकाल इति अदेशकाल इत्यस्य अर्थः उक्तः अस्ति किं देशकालव्यतिरिक्त पुनः अचित्त इति चित्तशब्दः सामान्यतः अत्र प्राणि अर्थे प्राणि इत्यर्थे प्राणिनः एव चित्तं भवति अचित्त इत्युक्ते अप्राणिवाचक शब्दाः अचित्त इत्युक्ते अप्राणिवाचकः शब्दः तदेव अचित्त आदेश कालात् अचित्ताद् इत्युक्ते अप्राणिवाचिनः आदेशकालाद् इत्युक्ते देशकालव्यतिरिक्ताद् तर्हि देशकालव्यतिरिक्त अप्राणिवाचिनः शब्देभ्यः ठक् स्यात् उक्तविषये उक्तविषये इत्युक्ते सो अस्य भक्तिः इति विषये उक्तविषयः सो अस्य भक्तिः इति उक्तविषयः तस्य अभिरुचिः इति इत्यादि अर्थे अर्थात् तत्र शब्दानां वैशिष्ट्यं नाम प्राणिवाचकशब्दाः न भवन्ति अप्राणिवाचकाः देशकालवाचकाः अपि न भवन्ति तान् विहाय अन्यत्र यस्य रुचिः अभिरुचिः अस्ति तादृशशब्देभ्यः किं भवति ठक् प्रत्ययः भवति उदाहरणं पश्यतु एतत् सामान्यपदार्थेषु रुचिः यदा अपूपा भक्तिः अस्य इति आपूपिकः खाद्यमस्ति अपूपः इत्युक्ते एकः खाद्यविशेषः
अपूपः इति यदा भवन्तः अप्पे इत्यादिकं वदन्ति तद् वस्तुतः अपूपः इति। यदा मराठी भाषायां वदति खलु अप्पे इति किमपि खाद्यं निर्माणं करोति तस्य संस्कृतशब्दः अस्ति अपूपः। तर्हि अपूपे अपूपा भक्तिः अस्य, अर्थात् तस्य भक्तिः तस्य अभिरुचिः कुत्र अस्ति, तद् खादितुं यस्य अभिरुचिः अस्ति सः कीदृशः, तस्य नाम अस्ति आपूपिकः। सः आपूपिकः अस्ति इत्युक्ते तस्य अर्थः कः, तस्य अपूपा अपूपे अथवा अपूपाया, अपूपा इति स्त्रीलिङ्गे अस्ति, अत्र अपूपः इति पुल्लिङ्गे अपि भवितुमर्हति। अपूपेषु रुचिः अस्ति, अभिरुचिः अस्ति, सः आपूपिकः। यस्य पायसे रुचिः अस्ति सः पायसिकः। पायसः अस्ति, घीर् अस्ति खलु, यस्य घीर् पायसे रुचिः अस्ति, पायसा कृतं पायसं, तत्र पायसे रुचिः यस्य अस्ति तर्हि सः पायसिकः। कथं प्रत्ययः अपूपा इति शब्दः, अपूपशब्दात् ठक् प्रत्ययः कित्तस्ति, पुनः कित्तस्ति, तर्हि अपूप ठक् हादिवृद्धि अपूप आपूप इति भवति। ठकारस्य ठ प्रत्ययस्य स्थाने ठ इत्यस्य स्थाने इक आदेशः भवति। ठस्येकः इति इक आदेशः भवति। तर्हि अपूप आपूप इक इति भवति प्रक्रिया। आपूप इक यस्य च इति अकारलोपः, तर्हि आपूप इक आपूपिक इति रूपं भवति। आपूपिक सुप्रत्यय ऋत्वे विसर्गे आपूपिकः इति रूपं भवति। आपूपिकः। एवमेव द्वितीयः शब्दः तत्र दत्तः अस्ति पायसिकः। पायसिकः इति शब्दः। पायसिकः इति शब्दस्य कः विग्रहः भवति, अर्थात् पयस् इति, तत्र पायसे यस्य रुचिः अस्ति, पयः भक्तिः अस्य। पयसि दुग्धे घीर् दुग्धम् इति सर्वम् आगच्छति तत्र पयस् इति मूलशब्दः। पयः पयसि पयांसि इति नपुंसकलिङ्गं रूपं पयः दुग्धमित्यर्थः। दुग्धे कृतमपि दुग्धमपि। पयस् प्लस ढक् एवमेव पूर्ववत् आदिवृद्धि पायस इति भवति। पायस इक पायसिक सुप्रत्यय ऋत्वे विसर्गे पायसिकः इति भवति। यदा प्राणिवाचक शब्दाः भवन्ति चेत् अयं नियमः नास्ति। तदेव अचित्तादिति किम् इति दलप्रयोजनम्। अचित्तादिति किम् इति दलप्रयोजनम् उक्तं। तत्र उक्तं दैवदत्तः। पश्यतु, देवदत्ते भक्तिः। देवदत्तः भक्तिः अस्य। देवदत्तः भक्तिः अस्य अर्थात् देवदत्ते तस्य सेवा अस्ति, रुचिः अस्ति इति। परन्तु देवदत्तशब्दः प्राणिवाचकः अस्ति, चित्तवाचकः, अचित्तं नास्ति। तेन कारणेन ततः ठक् प्रत्ययः न भवति। तद् दर्शयितुं तत्र अचित्त इति चित्तशब्दानां व्यावृत्तिनिमित्तम् अचित्त इति शब्दः। अदेशादिति देशकाल इति अदेशाद् अकालाद् इति किमर्थम्? अर्थात् देशकालवाचकात् भिन्नं। तत्र देशकालः देशवाचकः वा भवति, कालवाचकः भवति, तत्र अयं ठक् प्रत्ययः न स्यात्, न भवेत्। तदर्थं तत्र पश्यतु, सौघ्नः इति देशवाचकः अस्ति सुघ्नः, तेन कारणेन तत्र ठक् न भवति। कालवाचकः अस्ति ग्रीष्मः, तेन कारणेन तत्रापि ठक् प्रत्ययः न भवति। ग्रीष्मः इति शब्दः
ग्रीष्मः इति शब्दः तत्र कालवाचकः। तत्र कालवाचकशब्दात् देशवाचकशब्दात् च किं किं न भवेत् इति तत्र एषः प्रत्ययः ठक् प्रत्ययः न भवेत् इति तदर्थं सूत्रे अयं शब्दः दत्तः अस्ति। महाराजात् ठञ् इति अस्ति। महाराजात् ठञ् महाराजात् ठञ् महाराज शब्दः महाराजः भक्तिः अस्य इत्यर्थे महाराज शब्दात् ठञ् प्रत्ययः भवति। महाराजः भक्तिः अस्य इति विग्रहे इत्यर्थे किं भवति? महाराजः प्रथमान्त महाराज शब्दात् किं भवति? भक्तिः अस्य इत्यर्थे ठञ् प्रत्ययः भवति। तर्हि महाराजः भक्तिः अस्य इत्यर्थे महाराज शब्दात् ठञ् प्रत्ययः। ठञ् प्रत्ययस्य इक आदेशः, ठस्य इक आदेशः। तर्हि महाराज ठञ् यकारः इत्, महाराज ठ इत्यस्य इक आदेशः, महाराज इक यस्येति च इति इक अकारलोपः, महाराज इक महाराजिक इति शब्दः भवति। महाराजिक वासुदेव अर्जुनाभ्याम् इति अग्रिमं सूत्रम्। वासुदेव अर्जुनाभ्याम्, वासुदेव शब्दः अर्जुन शब्दः एतेभ्यः भक्तिः अस्य इत्यर्थे वुन् प्रत्ययः भवति। तत्र वासुदेवः भक्तिः अस्य इत्यर्थे वासुदेव शब्दात् वुन् प्रत्ययः समानार्थे भवति, भक्ति विषयः एव। वासुदेवः भक्तिः अस्य इति वासुदेवार्जुनाभ्यां वुन् इति सूत्रेण वुन् प्रत्ययः भवति। तर्हि किं भवति? वासुदेवः इत्येव अस्ति, वासुदेवः इत्येव अस्ति तत्र रूपं। वसुदेवे भक्तिः इति वासुदेवः नास्ति। वासुदेवः भक्तिः अस्य इति वासुदेव शब्दात् वुन् नकारः इत्, युवोरनाकौ इति अक आदेशः। युवोरनाकौ वु इत्यस्य स्थाने अक आदेशः भवति, युवोरनाकौ। तर्हि वासुदेव अक यस्य दिशा इति अकारलोपे वासुदेव अक, वासुदेवक। एवं अर्जुनः भक्तिः अस्य इत्यर्थे, अर्जुनः भक्तिः अस्य इत्यर्थे अर्जुन शब्दादपि वुन् प्रत्ययः भवति। अर्जुन शब्दादपि वुन् प्रत्ययः भवति। अर्जुन वुन् नकारस्य संज्ञा वु इत्यस्य अक आदेशः, युवोरनाकौ
व इत्यस्य अक आदेशः अर्जुन अक यस्य इति च इति अकारलोपः अर्जुन अक अर्जुनक अत्र आदिवृद्धिः न भवति किमर्थम् इत्युक्ते कुत्रापि तत्र नित्वा नित्वा खित्वा नास्ति गुन् अस्ति नकारः इति तत्र कश्चन विषयः अस्ति वयं पूर्वं पठितवन्तः वासुदेव शब्दं वयं पूर्वं पठितवन्तः वसुदेवस्य अपत्यम् इत्यर्थे ऋष्यन्धक वृष्णिकुरुभ्यश्च इति सूत्रं वयं पठितवन्तः ऋष्यन्धक वृष्णिकुरुभ्यश्च इति सूत्रं वयं पठितवन्तः कारणं तत्र वृष्णिवंशे अस्ति वासुदेवः तेन कारणेन वासुदेव शब्दाद् अण् प्रत्यये वासुदेव शब्दः भवति तेन गोत्रक्षत्रियाख्येभ्यो बहुलं बुञ् इति सूत्रेण बुञ् प्रत्ययः भवति तत्र वासुदेव शब्दः पूर्वमेव निष्पन्नः अस्ति एव वसुदेवस्य अपत्यम् इति वासुदेवः तत्र बुञ् प्रत्ययः अपि भवति ततः गोत्र क्षत्रियाख्येभ्यो बुञ् प्रत्ययः भवति चेत्